उत्तमकाव्यम्। चैत्रालयराज्यं कनकसेनः नाम राजा पालयति स्म। कनकसेनः स्वयं कविः आसीत्। सः आस्थाने स्थितानां कवीनां पण्डितानां च विषये विशेषादरं प्रकटयति स्म। तस्य आस्थानकविः नरसिंहशर्मा श्रेष्ठपण्डितः आसीत्। अनेकानि काव्यानि विलिख्य महाराजस्य गौरवपात्रम् आसीत् सः। कस्मिंश्चित् दिने यदा पण्डितसभायाः कार्यकलापः समाप्तः तदा महाराजः नरसिंहशर्माणं पश्यन् पृष्टवान्, कविवर्य, गतेषु 6 मासेषु भवता नूतनकाव्यं न रचितं, किमर्थमेवम् इति। क्षणकालस्य मौनस्य अनन्तरम् उक्तवान् नरसिंहशर्मा, प्रभो, एकत्र वार्धक्यं बाधते, अपरत्र लेखने इच्छा अपि दिने दिने क्षीयमाणा अस्ति, अतः काव्यलेखनं किमपि न जातम् इति। राजा किञ्चित् कालानन्तरम् उक्तवान्, भवता क्रियमाणं नूतनकाव्यवचनं मया न श्रूयते चेत् लोकः एव शून्यः निस्सारः च इति भासते। नरसिंहशर्मन्, अग्रिममासे एव युगादिपर्व खलु? तस्मिन् दिने श्रेष्ठम् एकं काव्यं विलिख्य तत्सभायां पठनीयं भवता। रसमाधुर्येण सभा रोमाञ्चिता यथा भवेत् तथा करणीयम्। एषः मम अभिलाषः इति। नरसिंहशर्मा दीर्घं निश्वस्य उक्तवान्, प्रभो, यथा कोकिलः वसन्तऋतौ एव कूजति, मयूरः वर्षाऋतौ एव यथा नृत्यति, कमलं सूर्यकिरणस्पर्शात् एव यथा विकसति, नीलोत्पलं यथा रात्रौ चन्द्रस्य शीतलकिरणस्पर्शात् एव विकसति, तथा कवेः मनः यदा भावनिर्भरं सत् स्पन्दते तदा एव उत्तमकाव्यं निर्मितं भवति इति। तावती काले राजीवाक्षः नाम युवकविः स्वस्य आसनात् उत्थाय, प्रभो, काव्यरचनार्थं स्पन्दनं स्फूर्तिः च आवश्यकम् इति तु सत्यम् एव। नरसिंहशर्मणा युक्तम् एव उक्तम्, परन्तु स्पन्दनं स्फूर्तिं च विना कवितासृष्टिरेव न भवति इत्यंशम् अहं न अङ्गीकरोमि। कवित्वं प्रकाशयितुम् अपेक्षितः परिसरः कविना स्वयमेव निर्मातव्यः। एषः मम अभिप्रायः। कविः स्वस्य असामर्थ्यम् अलसत्वं वा न अङ्गीकरोति, अतः सः स्फूर्तिः स्पन्दनं च आवश्यकम् इति वदति। पक्षिभिः पुष्पैः च सह मनुष्याणां तोलनं न युक्तम्। सुमहत् शिक्षणं दत्तं चेदपि पक्षिणः पुष्पाणि वा कवित्वं प्रदर्शयितुं न अर्हन्ति इति मन्दहासपूर्वकम् उक्तवान्। असूयापराः अन्ये कवयः राजीवाक्षस्य वचनानि श्रुत्वा करताडनं कृतवन्तः, परन्तु राजीवाक्षस्य वचनैः नरसिंहशर्मणः मुखं कोपेन अवमानेन च रक्तवर्णं जातम्। अनुक्षणं सः आसनात् उत्थाय, राजीवाक्ष, कानिचन प्रणयगीतानि लिखितवान् भवान्, उत्तमकवितायाः स्वरूपं कथं भवति इत्येव न जानाति। अत्युत्तमकविता कविहृदयात् उत्पद्यते, न तु मस्तिष्कतः इति उद्वेगमिश्रितस्वरेण उक्तवान्। राजीवाक्षः तु हसन् एव पुनः उक्तवान्, एवं तर्हि मस्तिष्कं नास्ति चेदपि हृदयम् अस्ति चेत् काव्यरचनं कर्तुं शक्यते इति सिद्धम् इति। अन्यकवयः सर्वे हसन्तः उपहासं कुर्वन्तः करताडनं कृतवन्तः। अन्यकविभिः कृतं व्यवहारं पश्यतः नरसिंहशर्मणः मनः नितरां खिन्नं जातम्। सः राजीवाक्षं कोपेन पश्यन्, एवं तर्हि मासाभ्यन्तरे एव एकं काव्यं रचयितुं शक्यते इति अभिप्रायः खलु भवतः इति पृष्टवान्।
आम्, मासाभ्यन्तरे निश्चयेन काव्यं रचयितुं शक्यते इति मन्दहासपूर्वकम् उक्तवान् राजीवाक्षः। तावत्पर्यन्तम् आसक्त्या शृण्वता स्थितेन महाराजेन उक्तम्, कविश्रेष्ठौ, भवतोः यः मया दत्तात् समयात् पूर्वम् उत्तमकाव्यरचनां करोति तस्मै विशेषपारितोषिकं दास्यामि। राजसभायां तस्य कनकाभिषेकं च निर्वर्तयिष्यामि। अर्धासनदानेन तं विशेषतः पुरस्करिष्यामि च इति। उभाभ्याम् अपि कविभ्याम् एतत् विनयेन अङ्गीकृतम्। तद्दिने गृहम् आगतस्य पत्युः मुखदर्शनात् एव तस्य पत्नी सुशीला ज्ञातवती यत् पतिः यथा पूर्वं प्रसन्नः नास्ति इति। यदा नरसिंहशर्मा भोजनार्थम् उपविष्टवान् तदापि किमपि चिन्तयति स्म। तस्य कर्णयोः राजीवाक्षेण उक्तानि वचनानि एव गुञ्जन्ति स्म। सुशीला तस्य समीपे उपविश्य प्रीत्या पृष्टवती, किं चिन्तयन् अस्ति भवान्? सभायां महाराजेन किमपि उक्तं वा इति। तस्मिन् समये पार्श्वगृहतः प्रत्यागता नरसिंहशर्मणः पुत्री मातुः वचनानि श्रुत्वा हसन्ती, पितुः आशयं खण्डयितुं महाराजस्य अपि धैर्यं नास्ति। राजसभायां पिता यद् वदति सा एव कविता, सः यद् लिखति तदेव काव्यम्, एवं ननु तात इति उक्तवती। नरसिंहशर्मा प्रीत्या पुत्रीं पश्यन्, पुत्री, भवत्या उक्तं युक्तम् एव आसीत् अद्यपर्यन्तम्, किन्तु अद्य स्थितिः तथा नास्ति। यतः अद्य राजीवाक्षः नाम युवकविः मया सह काव्यरचनास्पर्धार्थं स्थितवान् अस्ति इति वदन् तस्मिन् दिने प्रवृत्तं सर्वं विस्तरेण निरूपितवान्। राजीवाक्षस्य विचारं श्रुत्वा माधव्याः मुखं सन्तोषेण विकसितम्। पूर्वं सा यदा राजसभां गतवती आसीत् तदा तस्य आशुकाव्यं श्रुत्वा सन्तोषम् अनुभूतवती आसीत्। इदानीं तस्य नाम्नः श्रवणस्य अनन्तरं तस्याः नेत्रयोः पुरतः तदीयं सुन्दरं रूपं सकृत् आगत्य गतम्। किन्तु सः पितरम् एव स्पर्धार्थं निमन्त्रितवान् यत् तत् श्रुत्वा सा किञ्चिदिव कुपिता। सा हसन्ती एव पितरम् उक्तवती, राजीवाक्षः भवता सह स्पर्धां कर्तुम् इच्छति किम्? पर्वतेन सह युद्धं क्रियते अजेन इति। एतत् श्रुतवतः नरसिंहशर्मणः किञ्चिदिव सन्तोषः जातः। सः विना वचनं भोजनं समाप्य उत्थितवान्। ततः ताडपत्राणि स्वीकृत्य काव्यरचनाम् आरब्धवान् च। मानवजीवनस्य कांश्चित् अंशान् स्वीकृत्य प्रकृत्या सह तोलयन् सः काव्यरचनाम् अनुवर्तितवान्। प्रातःकालं बाल्यावस्थया, मध्याह्नं यौवनावस्थया, रात्रिं वार्धक्यावस्थया च तोलयन् सः अपूर्वशैल्या प्रकृतिं वर्णयन् काव्यं रचितवान्। तस्य जीवनचक्रम् इति शिरोनाम दत्तवान्। अहर्निशं परिश्रमं कृत्वा निश्चितसमये एव नरसिंहशर्मा काव्यं लिखितवान्। तेन बहुधा सन्तोषम् अनुभूतवान् सः। युगादिपर्वदिने नरसिंहशर्मा पत्न्या पुत्र्या च सह राजसभां प्रविष्टवान्। तस्मात् पूर्वम् एव राजीवाक्षः कविभिः सह सभायाम् उपविष्टवान् आसीत्। राजीवाक्षः माधवीं दृष्ट्वा हसितवान्। सा अपि तं दृष्ट्वा मन्दहासं प्रकटितवती। तावती काले महाराजः सभां प्रविष्टवान्। सर्वे आसनात् उत्थाय गौरवं सूचितवन्तः। महाराजः सभां दृष्ट्वा, अद्य युगादिपर्वं खलु, अधुना नरसिंहशर्मा राजीवाक्षः च नूतनसंवत्सरस्य शुभाशयं वदन्तौ
स्वस्य काव्यस्य वचनेन अस्मान् सन्तोषयतः इति उक्त्वा सिंहासने उपविष्टवान्। नरसिंहशर्मा उत्तमरीत्या काव्यस्य गानम् आरब्धवान्। सः एकैकं पद्यम् अपि भावनापूर्णतया गायति स्म। सर्वे मन्त्रमुग्धतया शृण्वन्ति स्म। यदा काव्यवचनं समाप्तं तदा सर्वे महता सन्तोषेण करताडनं कृतवन्तः। अनन्तरं राजीवाक्षस्य पर्यायः आगतः। सः स्यूते विद्यमानं ताडपत्रबन्धं स्वीकृत्य महाराजाय अर्पितवान्। तत्र एकमपि अक्षरं न आसीत्। एतद् दृष्ट्वा राजा कोपेन राजीवाक्षं पृष्टवान्, एतदेव भवता रचितं किम् इति। राजीवाक्षः मौनेन मन्दहासं प्रकटयन् स्थितवान्। राजा किञ्चित् कालानन्तरं किमपि स्मृत्वा राजीवाक्षम् अभिमानेन पश्यन् नरसिंहशर्मणम् अपूर्वकाव्यस्य निर्माणे प्रवर्तितवान् भवान् निश्चयेन श्लाघ्यः एव इति उक्तवान्। तदा पार्श्वे स्थितः मन्त्री, प्रभो, नरसिंहशर्मणः काव्यस्य निर्माणे एषः कथं प्रवर्तकः जातः? मया तु किमपि न ज्ञातम् इति आश्चर्येण उक्तवान्। एतत् श्रुत्वा महाराजः हसन् उक्तवान्, यद्यपि राजीवाक्षः स्वस्य कवितायाः सामर्थ्यं जानाति स्म एव, तथापि सः श्रेष्ठकविभिः सह स्पर्धां किमर्थम् अकरोत् इति किं ज्ञायते? नरसिंहशर्मणः कवितासरस्वतीं जागरयितुम् एव एषः तथा व्यवहृतवान्। स्पर्धाकारणतः नरसिंहशर्मणि काव्यरचनास्फूर्तिः उद्गता। ततः अपूर्वं काव्यं निर्मितम् अभवत्। अतः एव वयम् अद्य अपूर्वं काव्यम् आस्वादयितुम् अवकाशं प्राप्तवन्तः इति। एतत् श्रुत्वा आश्चर्यम् अनुभवन् नरसिंहशर्मा राजीवाक्षस्य समीपं गत्वा, राजीवाक्ष, भवद्विषये मया अन्यथा भावः प्राप्तः आसीत्, कृपया क्षन्तव्यः अहम् इति उक्तवान्। भवद्वारा उत्तमकाव्यं लेखयितव्यम् इति उद्देशेन सभायां मया कठिनवचनानि उक्तानि। अतः क्षमायाचना मया करणीया, न तु भवता इति उक्तवान् राजीवाक्षः विनयेन। अनन्तरं राजा महता वैभवेन नरसिंहशर्माणं सत्कृत्य कनकाभिषेकं निर्वर्तितवान्। अर्धासनदानेन अपि तं पुरस्कृतवान् सः। राजीवाक्षस्य माधव्याः च कटाक्षवीक्षणमन्दहासादिकं लक्षितवान् महाराजः। सत्कारकार्यक्रमस्य अनन्तरम् उक्तवान्, कविवर्य, एतस्मिन् शुभसन्दर्भे अन्यदेकं शुभकार्यं निश्चीयते चेत् वरम् इति मम अभिप्रायः इति। आज्ञाप्यतां तत् किमिति इति विनयेन उक्तवान् नरसिंहशर्मा। महाराजः गाम्भीर्येण हसन् उक्तवान्, राजीवाक्षं भवान् जामातृत्वेन स्वीकरोति चेत् सः कवितारचनायां भवतः साहाय्यं कुर्वन् स्फूर्तिजनकः भवेत् इति। एतत् श्रुत्वा नरसिंहशर्मा पुत्रीम् अपृच्छत्, किं भवती राजीवाक्षं परिणेतुं सिद्धा इति। भवता निर्णयः शिरोधार्यः मम इति लज्जया उक्तवती माधवी। अनन्तरं नरसिंहशर्मा राजीवाक्षं पश्यन् उक्तवान्, एतद्विषये भवतः अभिप्रायः कः इति अहं ज्ञातुमिच्छामि इति। तदा राजीवाक्षः सन्तोषेण उक्तवान्, मातापितृविहीनः अहम् अस्मि अनाथः। महाकवेः जामातृत्वं यदि प्राप्येत तर्हि तत् महत् सौभाग्यकरं भावयामि अहम् इति। हर्षपूर्णध्वनिना करताडनेन च कविपण्डितविभूषिता राजसभा एतं प्रस्तावं स्वागतीकृत्य अभिनन्दनम् अकरोत्। कथा समाप्ता।